श्री जगदंबिकायै नमः। श्रीमद्देवी भागवतमाहात्म्यं सृष्टौ या सर्गरूपा जगदवनविदौ पालिनी या च रौद्री संहारे चापि यस्या जगदिदमखिलं क्रीडनं या पराख्या पश्यन्ति मध्यमाथ तदनु भगवती वैखरी वर्णरूपा सा अस्मद्वाचं प्रसन्ना विधिहरिगिरीश आदिता अलङ्करोतु आराधिता अलङ्करोतु। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। ऋषयऊचुः सूत जीवसमाबह्वीः यस्त्वं श्रावयसि नः कथा मनोहराः पुण्याः व्यासशिष्या महामते सर्वपापकरं पुण्यं विष्णोः चरितमद्भुतम् अवतारकथा उपेतम् अस्माभिः भक्तितः श्रुतं शिवस्य चरितं दिव्यं भस्म रुद्राक्षयोः तथा स इतिहासं च माहात्म्यं श्रुतं तव मुखाम्बुजात् अधुना श्रोतुमिच्छामः पावनात् पावनं परं मुक्तिप्रदं नृणाम् अनायासेन सर्वशः तत्त्वं ब्रूहि महाभाग येन सिद्ध्यन्ति मानवाः कलौ अपि परं त्वत्तः न विद्मः संशयच्छिदम्। सूत उवाच साधु पृष्ठं महाभागाः लोकानां हितकाम्यया सर्वशास्त्रस्य यत्सारं तद्वः वक्ष्यामि अशेषतः तावत् गर्जन्ति तीर्थानि पुराणानि व्रतानि च यावत् न श्रूयते सम्यक् देवी भागवतं नरैः तावत् पाप अटवी नृणां क्लेशदा अभ्रकण्टका यावत् न परशुः प्राप्तः देवी भागवत अभिदः तावत् क्लेशावहं नृणाम् उपसर्ग महातमः यावत् नैव उदयं प्राप्तः देवी भागवत उष्णगुः। ऋषयऊचुः सूत महाभाग वद नः वदतां वर कीदृशं तत्पुराणं हि विधिः तत्श्रवणे च कः कतिभिः वासरैः एतत् श्रोतव्यं किञ्च पूजनं कैः मानवैः श्रुतं पूर्वं कान् कामान् अवाप्नुयुः। सूत उवाच विष्णोः अंशः मुनिर्जातः सत्यवत्यां पराशरात् विभज्य वेदांश चतुरः शिष्यान् अध्यापयत्पुरा व्राध्यानं द्विजबन्धूनां वेदेषु अनधिकारिणां स्त्रीणां दुर्मेधसां नृणां धर्मज्ञानं कथं भवेत् विचार्येत तु मनसा भगवान् बादरायणः पुराणसंहितां दद्यौ तेषां धर्मविधित्सया 18 पुराणानि स कृत्वा भगवान् मुनिः मामेव अध्यापयामास भारत आख्यानमेव च। देवी भागवतं तत्र पुराणं भोगमोक्षदं स्वयं तु श्रावयामास जनमेजय भूपतिं। पूर्वम् अस्य पिता राजा परीक्षित् तक्षक अहिनां सन्दष्टः तस्य संशुद्ध्यै राज्ञा भागवतं श्रुतं नवभिः दिवसैः श्रीमद्देव्या नवभिः दिवसैः श्रीमद्वेदव्यास मुख अम्बुजात् त्रैलोक्यमातरं देवीं पूजयित्वा विधानतः नवाह यज्ञे सम्पूर्णे परीक्षित् भूपतिः दिव्यरूपधरः देव्याः सालोक्यं तत्क्षणातगात् पितुः दिव्यां गतिं राजा विलोक्य जनमेजयः व्यासं मुनिं समभ्यर्च्य परामुदम् अवापः। 18 पुराणानां मध्ये सर्वोत्तमं परं देवी भागवतं नाम धर्मकामार्थमोक्षदं ये शृण्वन्ति सदा भक्त्या देव्याः भागवतीं कथां तेषां सिद्धिर्न दूरस्थाः तस्मात् सेव्या सदा नृभिः दिनम् अर्धं तद् अर्धं वा मुहूर्तं क्षणम् एव वा ये शृण्वन्ति नरा भक्त्या न तेषां दुर्गतिः क्वचित्। सर्वयज्ञेषु तीर्थेषु सर्वदानेषु यत्फलं सकृत्पुराणश्रवणात् तत्फलं लभते नरः। कृत आदौ बहवः धर्माः कलौ धर्मस्तु केवलं पुराणश्रवणात् अन्यः विद्यते न अपरः नृणां धर्म आचारविहीनानां कलौ अल्पायुषां नृषां व्यासः हिताय विददे पुराण आख्यं सुधारसं सुधां पिबन् एक एव नरः स्यात् अजरामरः देव्याः कथामृतं कुर्यात् कुलम् एव अजरामरम्। मासानां नियमो न अत्र
दिनानां नियमोऽपि न सदा सेव्यं देवी भागवतं नरैः आश्विने मधुमासे वा तपोमासे शुचौ तथा चतुर्षु नवरात्रेषु विशेषात् फलदायकम् अथो नवाह यज्ञो अयं सर्वस्मात् पुण्यकर्मणः फल अधिकप्रदानेन प्रोक्तः पुण्यप्रदः नृणां ये दुर्हृदः पापरताः विमूढाः मित्रद्रुहः वेदविनिन्दकाः च हिंसारताः नास्तिकमार्गसक्ताः नवाह यज्ञेन पुनन्ति ते कलौ परस्वदार हरणे अतिलुब्धाः ये वै नराः कल्मषभारभाजः गोदेवता ब्राह्मणभक्तिहीनाः नवाह यज्ञेन भवन्ति शुद्धाः तपोभिः उग्रैः व्रततीर्थसेवनैः दानैः अनेकैः नियमैः मकैश्च हुतैः जपैः यच्च फलं न लभ्यते नवाह यज्ञेन तद् आप्यते नृणां तथा न गङ्गा न गया न काशी न नैमिषं न मथुरा न पुष्करं पुनाति सद्यः बदरीवनं न यथा हि देवी मख एष विप्राः अथो भागवतं देव्याः पुराणं परतः परं धर्मार्थकाममोक्षाणाम् उत्तमं साधनं मथम् आश्विनस्य सिते पक्षे कन्या राशिगते रवौ महा अष्टम्यां सम् अभ्यर्च्य हैमसिंहासनस्थितं देवी प्रीतिप्रदं भक्त्या श्रीभागवतपुस्तकं दद्याद् विप्राय योग्याय स देव्याः पदवीं लभेत देवी भागवतस्य अपि श्लोक अर्धमेव वा भक्त्या यश्च पठेत् नित्यं स देव्याः प्रीतिभाग् भवेत् उपसर्गभयं घोरं महामारी समुद्भवम् उत्पातान् अखिलांश्चापि हन्ति श्रवणमात्रतः बालगृहकृतं यच्च भूतप्रेतकृतं भयं देवी भागवतस्य अस्य श्रवणात् याति दूरतः यस्तु भागवतं देव्याः पठेत् भक्त्या शृणोति वा धर्मम् अर्थं च कामं च मोक्षं च लभते नरः श्रवणात् वसुदेवः अस्य प्रसेन अन्वेषणे गतं चिरायितं प्रियं पुत्रं कृष्णं लब्ध्वा मुमोदः य एतां शृणुयात् भक्त्या श्रीमद्भागवतीं कथां भुक्तिं मुक्तिं च लभते भक्त्या यश्च पठेत् इमाम् अपुत्रः लभते पुत्रं दरिद्रः धनवान् भवेत् रोगी रोगात् प्रमुच्येत श्रुत्वा भागवत अमृतं वन्द्या वा काकवन्द्या वा मृतवत्सा च या अङ्गना देवी भागवतं श्रुत्वा लभेत पुत्रं चिरायुषं पूजितं यद्गृहे नित्यं श्रीभागवतपुस्तकं तद्गृहं तीर्थभूतं हि वसतां पापनाशकम् अष्टम्यां वा चतुर्दश्यां नवम्यां भक्तिसंयुतः यः पठेत् शृणुयात् वापि स सिद्धिं लभते पराम् पठन् द्विजः वेदविद अग्रणीः भवेत् बाहुप्रजातः धरणीपतिः स्यात् वैश्यः पठन् वित्तसमृद्धिं एति शूद्रोऽपि शृण्वन् स्वकुल उत्तमः स्यात् इति स्कन्दपुराणे मानसखण्डे श्रीमद्देवी भागवतमाहात्म्ये देवी भागवतश्रवणमाहात्म्ये वर्णनं नाम प्रथमोऽध्यायः। श्रीदेव्यै नमः। अथ द्वितीयोऽध्यायः। ऋषय ऊचुः वसुदेवः महाभागः कथं पुत्रम् अवाप्तवान् प्रसेनः कुत्र कृष्णेन भ्रमता अन्वेषितः कथं विधिना केन कस्माच्च देवी भागवतं श्रुतं वसुदेवेन सुमते वद सूत कथामिमां। सूत उवाच सत्राजिद्भोजवंशीयः द्वारवत्यां सुखं वसन् सूर्यस्य आराधने युक्तः भक्तश्च परमः सखा अतः कालेन कियता प्रसन्नः सविता अभवत् स्वलोकं दर्शयामास तद्भक्त्या प्रणयेन च तस्मै प्रीतश्च भगवान् स्यमन्तकमणिं ददौ स तं बिभ्रद्मणिं कण्ठे द्वारकाम् आजगामः दृष्ट्वा तं तेजसा भ्रान्ता मत्वा आदित्यं पुरौकसः कृष्णम् ऊचुः सम् अभ्येत्य
सुधर्मायाम् अवस्थितं एष आयाति सविता दिदृक्षुः त्वां जगत्पते श्रुत्वा कृष्णः तु तद्वाचं प्रहस्य उवाच संसदि सविता न एष भो बालाः सत्राजित् मणिना ज्वलन् स्यमन्तकेन च आयाति भास्वद्दत्तेन भास्वता अथ विप्रान् सम् आहूय स्वस्ति वाचान् पूर्वकं प्रावेशयत् सम् अभ्यर्च्य सत्राजित् स्वगृहे मणिं न तत्र मारी दुर्भिक्षं न उपसर्गभयं क्वचित् यत्र आस्ते स मणिः नित्यम् अष्टभार सुवर्णदः अतः सत्राजितः भ्राता प्रसेनः नाम कर्हिचित् कण्ठे बद्ध्वा मणिं सद्यः हयमारुह्य सैन्धवं मृगयार्थं वनं यातः तम् अद्राक्षीत् मृगाधिपः प्रसेनं हयं हत्वा सिंहः जग्राह तम्मणिं जाम्बवान् ऋक्षराजः अथ दृष्ट्वा मणिधरं हरिं हत्वा च तं बिलद्वारि मणिं जग्राह वीर्यवान् स तं मणिं स्वपुत्राय क्रीडनार्थम् अदात् प्रभुः अथ चिक्रीडबालो अपि मणिं सम्प्राप्य भास्वरं प्रसेने अनागते च अथ सत्राजित् पर्यतप्यथ न जाने केन निगतः प्रसेनः मणिम् इच्छता अथ लोकमुख उद्गीर्णा किं वदन्ति पुरे अभवत् कृष्णेन निगतः नूनं प्रसेनः मणिलिप्सुना स तं शुश्राव कृष्णो अपि दुर्यशो लिप्तम् आत्मनि मार्ष्टुं तस्य पदवीं पुरओकोभिः सह आगमत् गत्वा स विपिने अपश्यत् प्रसेनं हरिणा हतं ययौ मृगेन्द्रम् अन्विष्यन् असृग्बिन्दु अंकित अध्वना अथ कृष्णो हतं सिंहं बिलद्वारि विलोक्य च उवाच भगवान् वाचं कृपया पुरवासिनः तिष्ठध्वं यूयम् अत्रैव यावदागमं मम प्रविशामि बिलं तु एतत् मणिहारक लब्धये तथा इति उक्त्वा तु ते तस्तुः तत्रैव द्वारका ओकसः जगाम अन्तर्बिलं कृष्णः यत्र जाम्बवतः गृहं ऋक्षराजसुतं दृष्ट्वा कृष्णः मणिधरं तथा हर्तुम् ऐच्छन् मणिं तावत् धात्री चुक्रोशभीतवत् श्रुत्वा धात्री रवं सद्यः सम् आगत्य ऋक्षराट् तदा युयुधे स्वामिना साकम् अविश्रमम् अहर्निशम् एवं त्रिनवरात्रं तु महद्युद्धम् अभूतयोः कृष्ण आगमं प्रतीक्षन्तः तस्तुः द्वारी पुरवोकसः द्वादशाहं ततो भीत्या प्रतिजग्मुः निज आलयं तत्र ते कथयामासुः वृत्तान्तं सर्वमादितः सत्राजितं शपन्तः ते सर्वे शोक आकुलाभृशं वसुदेवः महाभागः श्रुत्वा पुत्रस्य तां कथां मुमोह स परिवारः तथा परमया शुचा चिन्तयामास बहुधा कथं श्रेयः भवेत् मम अथ आजगाम भगवान् देवर्षि ब्रह्मलोकतः उत्थाय तं प्रणम्य असौ वसुदेवः अभ्यपूजयत् नारदो अनामयं पृष्ट्वा वसुदेवं महामतिं पप्रच च यदुश्रेष्ठं किं चिन्तयसि तद्वद वसुदेव उवाच पुत्रो मे अतिप्रियः कृष्णः प्रसेन अन्वेषणाय तु पौरैः साकं वनं गत्वा निहतं तं तदैच्छत प्रसेनघातकं दृष्ट्वा बिलद्वारे मृतं हरिं द्वारी पौरान् अधिष्ठाप्य बिलान्तः गतवान् स्वयं बहवो दिवसाः याताः न आयाति अद्यापि मे सुतः अतः शोचामि तद्ब्रूहि येन लप्स्ये सुतं मुने नारद उवाच पुत्रप्राप्त्यै यदुश्रेष्ठ देवीम् आराधय अम्बिकां तस्या आराधनेन एव सद्यः श्रेयो हि अवाप्स्यसि वसुदेव उवाच भगवान् का हि सा देवी किं प्रभावा महेश्वरी कथम् आराधनं तस्याः देवर्षे कृपया वद नारद उवाच वसुदेव महाभाग शृणु संक्षेपतो मम देव्या महात्म्यम् अतुलं को वक्तुं विस्तरात् क्षमः या सा भगवती नित्या सच्चिदानन्दरूपिणी परात्परतरा देवी
यया व्याप्तम् इदं जगत् यद् आराधनतः ब्रह्मा सृजति इदं चराचरं यां च स्तुत्वा विनिर्मुक्तः मधुकैटभाजात् भयात् विष्णुः यत्कृपया विश्वं बिभर्ति भगवान् इदं रुद्रः संहर्ते यस्याः कृपा अपाङ्गनिरीक्षणात् संसारबन्धहेतुः या सा एव मुक्तिप्रदायिनी सा विद्या परमादेवी सा एव सर्वेश्वरेश्वरी नवरात्रविधानेन सम्पूज्य जगदम्बिकां नव अहोभिः पुराणं च देव्या भागवतं शृणु यस्य श्रवणमात्रेण सद्यः पुत्रम् अवाप्स्यसि भुक्तिर्मुक्तिर्न दूरस्थाः पठतां शृण्वतां नृणाम् इत्युक्तः नारदेन असौ वसुदेवः प्रणम्य तम् उवाच परया प्रीत्या नारदं मुनिसत्तमं वसुदेव उवाच भगवन् तव वाक्येन संस्मृतं वृत्तम् आत्मनः श्रूयतां तच्च वक्ष्यामि देवी माहात्म्यसम्भवं पुरा नभोगिरा कंसः देवकी अष्टमगर्भतः ज्ञात्वा आत्ममृत्युं पापः मां स भार्यं निरुणद्भिया कारागारे अहम् अवसं देवक्या सह भार्यया जातं सम् अवदीत् पुत्रं कंसो अपि पापकृत् षट्पुत्रा निहताः तेन तदा शोकाकुला भृशम् आतप्यद् देवकी देवी नक्तं दिवम् अनिन्दिता तदा अहं गर्गमाहूय मुनिं नत्वा अभिपूज्य च निवेद्य देवकी दुःखम् अवोचम् पुत्रकाम्यया भगवन् करुणासिन्धो यादवानां गुरुः भवान् आयुष्मत्पुत्र सम्प्राप्ति साधनं वद मे मुने ततो गर्गः प्रसन्नात्मा मामुवाच दयानिधिः गर्ग उवाच वसुदेव महाभाग शृणु तत्साधनं परं या सा भगवती दुर्गा भक्तदुर्गतिहारिणी ताम् आराधय कल्याणीं सद्यः श्रेयो हि अवाप्स्यसि यद् आराधनतः सर्वे सर्वान् कामान् अवाप्नुयुः न किञ्चित् दुर्लभं लोके दुर्गा अर्चनवतां नृणाम् इत्युक्तो अहं मुदा युक्तः स भार्यः मुनिपुङ्गवं प्रणम्य परया भक्त्या प्रोवाचं विहित अञ्जलिः वसुदेव उवाच यदि अस्ति भगवन् प्रीतिः मयि ते करुणानिधे तदा गुरो मदर्थे त्वं सम् आराधय चण्डिकाम् निरुद्धः कंसगृहे गेहे अहं न किञ्चित् कर्तुमुत्सहे अतः त्वमेव दुःख अद्देहे माम् उद्धर महामते इत्युक्तस्तु मया प्रीतः प्रोवाच पुङ्गवः वसुदेव तव प्रीत्या करिष्यामि हितं तव अतः गुरुः मुनिः प्रीत्या मया सम्प्रार्थितः अगमत् आरिरादयिषुः दुर्गां विन्द्या अद्रिं ब्राह्मणैः सह तत्र गत्वा जगद्धात्रीं भक्त अभीष्टप्रदायिनीम् आराधयामास मुनिः जपपाठपरायणः ततः समाप्ते नियमे वागुवाच अशरीरिणी प्रसन्ना अहं मुने कार्यसिद्धिः तव भविष्यति भूभारहरणार्थाय मया सम्प्रेरितः हरिः वसुदेवस्य देवक्यां स्व अंशेन अवतरिष्यति कंसभीत्या तम् आदाय बालम् आनकदुन्दुभिः प्रापयिष्यति सद्यस्तु गोकुले नन्दवेश्मनि यशोदा तनयां नीत्वा स्वगृहे कंसभूभुजे दास्यति अथ च तां हन्तुं कंस आक्षेप्स्यति क्षितौ सा तद्हस्तात् विनिर्गत्य सद्यः दिव्यवपुःधरा मदंशभूता विन्द्या अद्रौ करिष्यति जगद्हितम् इति तद्वचनं श्रुत्वा प्रणम्य जगदम्बिकां गर्गः मुनिः प्रसन्नात्मा मथुराम् आगमत्पुरीम् ओके वरदानं महादेव्याः गर्गाचार्य मुखात् अहं श्रुत्वा स भार्यः सम्प्रीतः परामुदम् अथ अगमम् तदारभ्य परं जाने देवी माहात्म्यमुत्तमम् अधुनापि हि देवर्षे श्रुतं तव मुखाम्बुजात् अथो भागवतं देव्याः त्वमेव श्रावय प्रभो
मद्भाग्यादेव देवर्षे सम्प्राप्तो असि दयानिधे वसुदेव वचः श्रुत्वा नारदः प्रीतमानसः सुदिने शुभनक्षत्रे कथारम्भमथ अकरोत् कथा विगादार्थं द्विजा जेपुः नवाक्षरं मार्कण्डेयपुराण उक्तं पेटुः देव्याः स्तवं तथा प्रथमस्कन्दम् आरभ्य श्रीनारदमुख उद्गतं शुश्राव वसुदेवश्च भक्त्या भागवता अमृतम् शुश्राव वसुदेवश्च भक्त्या भागवत अमृतं नवमे अहनी कथा पूर्तौ पुस्तकं वाचकं तथा प्रसन्नः पूजयामास वसुदेवः महामनाः अथ तत्र बिलस्य अन्तः कृष्णजाम्बवतोः मृदे कृष्णमुष्टि विनिष्पात श्लथ अङ्गः जाम्बवान् अभूत् अथ आगतस्मृतिः सोऽपि भगवन्तं प्रणम्य च उवाच परया भक्त्या स्व अपराधं क्षमापयन् ज्ञातो असि रघुवर्यत्वं यद्रोषात् सरितां पतिः क्षोभं जगाम लङ्का च रावणः स अनुगः हतः स एव असि भवान् भवान् मद्दौरात्म्यं क्षमस्व भोः ब्रूहि यत् करणीयं मे भृत्यो अहं तव सर्वथा श्रुत्वा जाम्बवतः वाचम् अब्रवीत् जगदीश्वरः मणिहेतोः इह प्राप्ता वयं रुक्षपदे बिलं रुक्षराजः ततप्रीत्या कन्यां जाम्बवतीं निजां ददौ कृष्णाय सम्पूज्य स्मयन्तकमणिं तथा स तां पत्नीं समादाय मणिं कण्ठे तदा अददत् अभिमन्त्र्य ऋक्षराजः राजं च प्रतस्ते द्वारकां प्रति कथा समाप्ति दिवसे वसुदेव उदारदीः ब्राह्मणान् भोजयामास दक्षिणाभिः अतोषयत् आशीर्वाचं प्रयुञ्जाना द्विजा यत्समये हरिः आजगाम क्षणे तस्मिन् पत्न्या सह मणिं ददत् भार्यया सहितं कृष्णं वसुदेव पुरोगमाः दृष्ट्वा हर्षाश्रुपूर्ण अक्षाः समवापुः परामुदं देवर्षिनारदश्च अथ कृष्ण आगमनहर्षितः आमन्त्र्य वसुदेवं च कृष्णं ब्रह्मसभां ययौ हरिचरितमिदं यत्कीर्तितं दुर्यशोग्रं पठति विमलभक्त्या शुद्धचित्तः शृणोति स भवति सुखपूर्णः सर्वदा सिद्धकामः जगति च वपुषो अन्ते मुक्तिमार्गं लभेच्छ इति श्रीस्कन्दपुराणे मानसखण्डे श्रीमद्देवी भागवतमाहात्म्ये द्वितीयोऽध्यायः श्री जगदम्बार्पणमस्तु। अथ तृतीयोऽध्यायः सूत उवाच अथ इतिहासम् अन्यच्च शृणुध्वं मुनिसत्तमाः देवी भागवतस्य अस्य माहात्म्यं यत्र गीयते एकदा कुम्भयोनिस्तु लोपामुद्रापतिः मुनिः गत्वा कुमारम् अभ्यर्च्य पप्रच्छ विविधाः कथाः न तस्मै भगवान् स्कन्दः कथयामास भूरिशः दानतीर्थव्रतादीनां माहात्म्य उपचिताः कथाः वारणस्याश्च माहात्म्यं मणिकर्णी भवं तथा गङ्गायाश्चापि तीर्थानां वर्णितं बहुविस्तरं श्रुत्वा अथ स मुनिः प्रीतः कुमारं भूरिवर्चसं पुनः पप्रच्छ लोकानां हितार्थं कुम्भसम्भवः अगस्त्य उवाच भगवान् स्तारक अराते देवी भागवतस्य तु माहात्म्यं श्रवणे तस्य विधिं चापि वद प्रभो। देवी भागवतं नाम पुराणं परम उत्तमं त्रैलोक्यजननी साक्षात् गीयते यत्र शाश्वती। स्कन्द उवाच श्रीभागवतमाहात्म्यं को वक्तुं विस्तराच्छमः शृणु संक्षेपतः ब्रह्मन् कथयिष्यामि साम्प्रतं या नित्या सच्चिदानन्दरूपिणी जगदम्बिका साक्षात् सम् आश्रिता यत्र भुक्तिमुक्तिप्रदायिनी अतस्तद् वाङ्मयी मूर्तिः देवी भागवते मुने पठनात् श्रवणात् यस्य न किञ्चित् इह दुर्लभम् आसीद् विवस्वतः पुत्रः श्राद्धदेवी देव इति श्रुतः सः अनपत्यः अकरोत् इष्टिं
वसिष्ठ अनुमतो नृपः होतारं प्रार्थयामास श्रद्धा अथ दयिता मनोः कन्या भवतु मे ब्रह्मन् तथा उपायः विधीयतां मनसा चिन्तयन् होता कन्यामेव आजुहोत् हविः ततस्तद् व्यभिचारेण कन्या इळा नाम च अभवत् अथ राजा सुतां दृष्ट्वा प्रोवाच विमना गुरुं कथं सङ्कल्पवैषम्यम् इह जातं प्रभो तव तच्छ्रुत्वा स मुनिः दद्यौ ज्ञात्वा होतुः व्यतिक्रमम् ईश्वरं शरणं याथ इळायाः पुंसत्वकाम्यया मुनेः तपप्रभावाच्च परेश अनुग्रहात् तथा पश्यतां सर्वलोकानाम् इळा पुरुषताम् अगात् गुरुणा कृतसंस्कारः सुद्युम्नः अथ मनोः सुतः निधिः बभूव विद्यानां सरितामिव सागरः अथ कालेन सुद्युम्नः तारुण्यं सम् अवाप्य च मृगयार्थं वनं यातः हयमारुह्य सैन्धवं वनात् वनान्तरं गच्छन् बहु बभ्रामस अनुगः दैवात् हस्तात् हेमाद्रेः स कुमारः वनं ययौ दैवात् अधस्तात् हेमाद्रेः स कुमारः वनं ययौ कस्मिंश्चित् समये यत्र भार्यया अपर्णया सह अरमत् देवदेवस्तु शङ्करः भगवान् मुदा तदा तु मुनेः तत्र शिवदर्शनलालसाः आजग्मुः अथ तान् दृष्ट्वा गिरिजा व्रीडिता अभवत् रममाणौ तु तौ दृष्ट्वा गिरिशौ संश्रितव्रताः निवृत्ताः मुनयः जग्मुः वैकुण्ठनिलयं तदा प्रियायाः अन्विच्छन् शिवः अरण्यं शशापः अद्य आरभ्य विषेत्यः अत्र पुमान् योषित् भवेत् इति तथ आरभ्य तं देशं पुरुषाः वर्जयन्ति तत्र प्रविष्टः सुद्युम्नः बभूव प्रमदोत्तमा भूतान् अनुगान् अश्वं वडवां वीक्ष्य विस्मितः अतः सा सुन्दरी योषा विचचार वने वने एकदा सा जगाम अथ बुधस्य आश्रमसन्निधौ दृष्ट्वा तां चारु सर्वाङ्गीं पीन उन्नतपयोदरां बिम्बोष्ठीं कुन्ददशनां सुमुखीम् उत्फलेक्षणाम् अनङ्गशरविद्ध अङ्गः चकमे भगवान् बुधः सापि तं चकमे सुब्रूः कुमारं सोमनन्दनं ततस्तस्य आश्रमे अवात्सीत् रममाणा बुधेन सा अथ कालेन कियता पुरूरवसम् आत्मजं स तस्यां जनयामास मित्रावरुणसम्भव अथ वर्षेषु यातेषु कदाचित् सा बुध आश्रमे स्मृत्वा स्वं पूर्ववृत्तान्तं दुःखिता निर्जगामः गुरोः अथ आश्रमं गत्वा वसिष्ठस्य प्रणम्य तं निवेद्य वृत्तं शरणं ययौ पुंसत्वम् अभीप्सति वसिष्ठः ज्ञातवृत्तान्तः गत्वा कैलासपर्वतं सम्पूज्य शम्भुं तुष्टाव भक्त्या परमया युतः वसिष्ठ उवाच नमो नमः शिवाय अस्तु शङ्कराय कपर्दिने गिरिजा अर्ध अङ्गदेहाय नमस्ते चन्द्रमौळये मृडाय सुखदात्रे ते नमः कैलासवासिने नीलकण्ठाय भक्तानां मुक्तिप्रदायिने शिवाय शिवरूपाय प्रपन्नभयहारिणे नमो वृषभवाहाय शरण्याय परमात्मने ब्रह्म विष्णु ईशरूपाय सर्गस्थितिलयेषु च नमो देवादिदेवाय वरदाय पुर अरये यज्ञरूपाय यजतां फलदात्रे नमो नमः गंगाधराय सूर्य इंदुशिखिने शिखिनेत्राय ते नमः एवं स्तुतः स भगवान् प्रादुरासीत् जगत्पतिः वृषारूढः अम्बिका उपेतः कोटिसूर्यसमप्रभः रजताचल संकाशः त्रिनेत्रश्चन्द्रशेखरः प्रणतं परितुष्टात्मा प्रोवाच मुनिसत्तमं श्रीभगवानुवाच वरं वरय विप्रश्ये यत्ते मनसि वर्तते इत्युक्तः तं प्रणम्य नीला पुंसत्वम् अभ्यर्थयन् मुनिः अतः प्रसन्नः भगवान् उवाच मुनिसत्तमं
मासं पुमान् स भविता मासं नारी भविष्यति इति प्राप्य वरं शम्भोः महर्षि जगदम्बिकां वरदान उन्मुखीं देवीं प्रणनाम महेश्वरीं कोटिचन्द्रकलाकान्तिं सुस्मितां परिपूज्य च तुष्टा भक्त्या सततम् इलायाः पुंसत्वकाम्यया जयदेवी महादेवी भक्तानुग्रहकारिणी जय सर्वसुर आराध्ये जय अनंत गुणालये नमो नमस्ते देवेशी शरणागतवत्सले जय दुर्गे दुःखहन्त्री दुष्ट दैत्य निषूदिनी भक्तिगम्ये महामाये नमस्ते जगदम्बिके संसारसागर उत्तार पोतीभूत पदाम्बुजे ब्रह्मादयो अपि विबुधाः त्वत्पादाम्बुजसेवया विश्वसर्गस्थितिलय प्रभुत्वं सम् अवाप्नुयुः प्रसन्ना भव देवेशी चतुर्वर्गप्रदायिनी कः त्वां स्तोतुं क्षमः देवी केवलं प्रणतो अस्मि अहम् एवं स्तुता भगवती दुर्गा नारायणी परा भक्त्या वसिष्ठमुनिना प्रसन्ना तत्क्षणादभूत् तदा उवाच महादेवी प्रणत आर्तिहरि मुनिं सुद्युम्न भवनं गत्वा कुरु भक्त्या मदर्चनं सुद्युम्नं श्रावय प्रीत्या पुराणं मत्प्रियङ्करं देवी भागवतं नाम नव अहोभिः द्विजोत्तम श्रवणादेव सततं पुंसत्वम् अस्य भविष्यति इत्युक्त्वा स तिरोधानं गच्छतः स्म शिवेश्वरौ वसिष्ठः तां दिशं नत्वा समागत्य आश्रमं निजं समाहूय च सुद्युम्नं देवी आराधनमादिशत् आश्विनस्य सिते पक्षे सम्पूज्य जगदम्बिकां नवरात्रविधानेन श्रावयामास भूपतिं श्रुत्वा भक्त्यापि सुद्युम्नः श्रीमद्भागवतामृतं प्रणम्य अभ्यर्च्य च गुरुं लेभे पुंसत्वं निरन्तरं राज्य आसने अभिषिक्तः तु वसिष्ठेन महर्षिणा भुवं शशास धर्मेण प्रजाः चैव अनुरञ्जयन् ईजे च विविधैः यज्ञैः सम्पूर्णवरदक्षिणैः पुत्रेषु राज्यं सन्दिश्य प्राप देव्याः सलोकताम् इति कथितम् अशेषं स इतिहासं च विप्राः यदि पठति सुभक्त्या मानवः वा शृणोति स इह सकलकामान् प्राप्य देव्याः प्रसादात् परम् अमृतम् अथ अन्ते याति देव्याः सलोकम् इति श्रीस्कन्दपुराणे मानसखण्डे श्रीमद्देवी भागवतमाहात्म्ये तृतीयोऽध्यायः श्रीहरये नमः। श्री जगदम्बार्पणमस्तु। अथ चतुर्थोऽध्यायः। सूत उवाच इति श्रुत्वा कथां दिव्यां विचित्रां कुम्भसम्भवः शुश्रूषुः पुनराह इदं विशाखं विनयान्वितः अगस्त्य उवाच देवसेनापते देव विचित्रा इयं श्रुता कथा पुनरन्यच्च माहात्म्यं वद भागवतस्य मे। स्कन्द उवाच मित्रावरुणसम्भूत मुने शृणु कथामिमां यत्र एकदेशं देशमहिमा प्रोक्तः भागवतस्य तु वर्ण्यते धर्मविस्तारः गायत्रीम् अधिकृत्य च गायत्र्या महिमा यत्र तद् भागवतम् इष्यते। भगवत्या इदं यस्मात् तस्मात् भागवतं विदुः। ब्रह्म विष्णु शिवाराध्या परा भगवती ही सा ऋतवाक् इति विख्यातः मुनिः आसीत् महामतिः। तस्य पुत्रः अभवत्काले गण्डान्ते पौष्णबान्ति मे स तस्य जातकर्मादि क्रियाः चक्रे यथाविधि चूडा उपनयनादींश्च संस्कारानपि स अकरोत्। यथ आरभ्य जातो असौ पुत्रः तस्य महात्मनः तत एव तस मुनिः शोक रोग आकुलो अभवत्। रोषलोभपरीतात्मा तथा मातापि तस्य च बहु रोगार्दिता नित्यं शुचा दुःखी कृता भृशं ऋतवाक् स मुनिः चिन्ताम् अवाप भृशुदुःखितः। किम् एतत् कारणं जातं पुत्रः मे अत्यन्त दुर्मतिः कस्यचित् मुनिपुत्रस्य बलात् पत्नीं जहार च। मेने शिक्षां पितुः न असौ न च मातुः विमूढधीः। ततो विषण्णचित्तस्तु ऋतवाक् अब्रवीत् इदम् अपुत्रता वरं नृणां न कदाचित् कुपुत्रता। पितॄन् कुपुत्रः स्वर्याथा निरये
यातात् निरये पातयति अपि यावत् जीवेत् सदा पित्रोः केवलं दुःखदायकः पित्रोः दुःखाय दिग्जन्म कुपुत्रस्य च पापिनः सुहृदां न उपकाराय न अपकाराय वैरिणाम् धन्याः ते मानवाः लोके पुत्रः यद्गृहे स्थितः परोपकारशीलाश्च पितुः मातुः सुखावहः कुपुत्रेण कुलं नष्टं कुपुत्रेण हतं यशः कुपुत्रेण इह च अमुत्र दुःखं निरय यातनाः कुपुत्रेण अन्वयः नष्टः जन्म नष्टं कुभार्यया कुभोजनेन दिवसः कुमित्रेण सुखं कुतः स्कन्द उवाच एवं दुष्टस्य पुत्रस्य दुष्टैः आचरणैः मुनिः तप्यमानो अनिशं काले गत्वा गर्गम् अपृच्छत ऋतवागुवाच भगवान् स्वामहं प्रष्टुमिच्छामि वद तत्प्रभो ज्योतिश्शास्त्रस्य च आचार्य पुत्रदौशील्यकारणं गुरुशुश्रूषया वेदा अधीता विधिवत् मया ब्रह्मचारिव्रतं तीर्त्वा विवाहः विधिवत् कृतः भार्यया सह गार्हस्थ्य धर्मश्च अनुष्ठितो अनिशं पञ्चयज्ञविधानां च मया अकारि यथाविधि नरकात् बिभ्यता विप्र न तु कामसुख इच्छया गर्भाधानं च विधिवत् पुत्र प्राप्त्यै मया कृतं पुत्रो अयं मम दोषेण मातुः दोषेण वा मुने जातः दुःख आवहः पित्रोः दुःशीलः बन्धुशोकदः एतत् निशम्य वचनं गर्गाचार्यः मुनेः तदा विचार्य सर्वं तद्हेतुं ज्योतिर्विद् वाचम् अब्रवीत् गर्ग उवाच मुने नैव अपराधः ते न मातुः न कुलस्य च रेवती अन्तं तु गण्डान्तं पुत्रदौशील्यकारणं दुष्टे काले यथो जन्म पुत्रस्य तव भोः मुने तेन एव तव दुःखाय न अन्यः हेतुः मनागपि तद्दुःखशान्तये ब्रह्मन् जगतां मातरं शिवां सम् आराध्य यत्नेन दुर्गां दुर्गतिनाशिनीं गर्गस्य वचनं श्रुत्वा ऋतवा क्रोधमूर्छितः रेवतीं तु शशाप असौ व्योम्नः पततु रेवती दत्ते शापे तु तेन अथ पूष्णः भञ्जपपातकात् पूष्णोः भञ्जपपातकात् कुमुद अद्रौ भासमानं सर्वलोकस्य पश्यतः ख्यातः रेवतकः च अभूत् तत्पातात् कुमुदाचलः अतीव रमणीयश्च ततः प्रभृति सो अपि अभूत् दत्वा शापं च रेवत्यै गर्ग उक्तिविधिना मुनिः सम् आराध्य अम्बिकां देवीं सुखसौभाग्य बाक् अभूत् सुखसौभाग्यबाक् अभूत् स्कन्द उवाच रेवती रुक्षस्य यत्तेजः तस्मात् जाता तु कन्यका रूपेण अप्रतिमा लोके द्वितीया श्रीरिव अभवत् अथ तां प्रमुचः कन्यां रेवती कान्तिसम्भवां दृष्ट्वा नाम चकार अस्याः रेवती इति मुदा मुनिः निन्ये अत स्व आश्रमे च येनां पोषयामास धर्मतः ब्रह्मर्षिः प्रमुचः नाम कुमुद अद्रौ सुतामिव अथ कालेन च प्रौढां दृष्ट्वा तां रूपशालिनीं स मुनिः चिन्तयामास को अस्याः योग्यः वरो भवेत् बहुधा अन्वेषयन् तस्याः न आससाद उचितं पतिं ततो अग्निशालां संविश्य मुनिः तुष्टावपावकं कन्यावरं तदा आशंसत् प्रीतः तमपि हव्यवाट् धर्मिष्ठः बलवान् वीरः प्रियवाग् अपराजितः दुर्गमो भविता भर्ता मुने अस्याः पृथ्वीपतिः इति श्रुत्वा वचः वह्नेः प्रसन्नः अभूत् मुनिः तदा दैवात् आकेटकव्याजात् तत्क्षणात् आगतो नृपः दुर्दमः नाम मेधावी तस्य आश्रमपदं मुनेः पुत्रः विक्रमशीलस्य बलवान् वीर्यवत्तरः कालिन्दीजठरे जातः प्रियव्रतकुल उद्भवः मुनेः आश्रमम् आविश्य तम् अदृष्ट्वा महामुनिम् आमन्त्र्य तां प्रिये
च इति रेवतीं पृष्टवान् नृपः। राजोवाच महर्षि भगवान् अस्मात् आश्रमात् क्व गतः प्रिये तत्पादौ द्रष्टुमिच्छामि वद कल्याणी तत्त्वतः। कन्या उवाच अग्निशालाम् उपगतः महाराजा महामुनिः निश्चक्राम आश्रमात् तूर्णं राजा अपि आकर्ण्य तद्वचः। अथ अग्निशालाद्वारस्थं राजानं दुर्दमं मुनिः राजलक्षणसंयुक्तम् अपश्यत् प्रश्रयानथं प्रणनाम च तं राजा। मुनिः शिष्यम् उवाचः गौतम आनीयताम् अर्घ्ययोग्यो अस्ति भूपतिः आगतः चिरकालेन जामाता इति विशेषतः। इत्युक्त्वा अर्घ्यं ददौ तस्मै सोऽपि जग्राह चिन्तयन्। मुनिः आसनमासीनं गृहीत अर्घ्यं च भूपतिम् आशीर्भिः अभिनन्द्य अथ कुशलं चापि अपृच्छत। अपि ते अनामयं राजन् बले कोशे सुहृत्सु च भृत्ये अमात्ये पुरे देशे तथा आत्मनि जनाधिप। भार्या अस्ति ते कुशलिनी यतः सा अत्रैव तिष्ठति। अतो न पृच्छामि अस्याः ते च अन्यासां कुशलं वद। राजोवाच भगवान् स्वत्प्रसादेन सर्वत्र अनामयं मम एतत् कुतूहलं ब्रह्मन् मद्भार्या का अत्र विद्यते। ऋषिर्वाच रेवती नाम ते भार्या रूपेण अप्रतिमा भुवि विद्यते अत्र कथं पत्नीं तां न वेत्सि महीपते। राजोवाच सुभद्राद्याः तु या भार्याः मम सन्ति गृहे विभो जानामि तास्तु भगवन् न एव जानामि रेवतीं। ऋषिर्वाच प्रिय इति साम्प्रतं राजन् त्वया उक्ता या महामते सा विस्मृता क्षणादेव या ते श्लाघ्यतमा प्रिया। राजोवाच त्वया उक्तं यन्मृषा तत् न तथा एव आमन्त्रिता मया मुने दुष्टः न मे भावः कोपं मा कर्तुमर्हसि। ऋषिर्वाच राजन् उक्तं त्वया सत्यं न भावः दूषितः त्वया तव मन्निना प्रेरितेन इत्थं भवता व्याहृतं वचः। अद्य पृष्टः मया वह्निः को अस्या भर्ता भविष्यति तेन उक्तं दुर्दमो राजा भविता अस्याः पतिः ध्रुवम्। तदा आदस्व मया दत्ताम् इमां कन्यां महीपते प्रिये इति आमन्त्रिता पूर्वं मा विचारं कुरुषभोः। श्रुत्वा एतत् सो अभवत् तूष्णीं चिन्तयन् मुनिभाषितं वैवाहिकं विधिं तस्य मुनिः कर्तुं समुद्यतः। अथ उद्यतं विवाहाय दृष्ट्वा कन्या अब्रवीत् मुनिं रेवती ऋक्षे विवाहो मे तात कर्तुं त्वम् अर्हसि। ऋषिर्वाच वत्से विवाहयोग्यानि सन्ति अन्यऋक्षाणि भूरिशः रेवत्यां कथम् उद्वाहः पौष्णवं न दिवि स्थितम्। कन्या उवाच रेवती ऋक्षां विना कालः मम उद्वाहः उचितो न हि अतः सम्प्रार्थयामि एतत् विवाहं पौष्णवे कुरु। ऋषिर्वाच ऋतवाङ्मुनिना पूर्वं रेवतीवं निपातितं बान्तरे चेत् न ते प्रीतिः विवाहः स्यात् कथं तव। कन्या उवाच तपः किं तप्तवान् एक ऋतवाकेव केवलं भवता किं तपो न ईदृक् तप्तं वाक्काय मानसैः जगत्स्रष्टुं समर्थः त्वं वेद्मि अहं ते तपोबलं रेवती ऋक्षं दिवि स्थाप्य मम उद्वाहं पितः कुरु। ऋषिर्वाच एवं भवतु भद्रं ते यथा एव त्वं ब्रवीषि मां त्वत्कृते सोममार्गे अहं स्थापयामि अद्य पौष्णवम्। स्कन्द उवाच एवमुक्त्वा मुनिः तूर्णं पौष्णवं स्वतपोबलात् यथा पूर्वं तथा चक्रे सोममार्गे घटोद्भव। रेवती नाम्नि नक्षत्रे विवाहविधिना मुनिः रेवतीं प्रददौ राज्ञे दुर्दमाय महात्मने कृत्वा विवाहं कन्यायाः मुनिराजानमब्रवीत् किं ते अभिलषितं वीर वद तत् पूरयामि अहं। राजोवाच मनोः स्वायम्भुवस्य अहं वंशे जातो अस्मि हे मुने मन्वन्तरादिवं पुत्रं त्वत्प्रसादात् च कामये। मुनिर्वाच यदि एषा कामना ते अस्ति देव्याः आराधनं कुरु भविष्यति एव ते पुत्रः मनुः मन्वन्तराधिपः।
मुनिरुवाच देवी भागवतं नाम पुराणं यत्तु पञ्चमं कृत्वः तु तच्छ्रुत्वा लप्स्यसे अभिमतं सुतं रेवत्यां रैवतो नाम पञ्चमः भवितामनुः वेदवित् शास्त्रतत्त्वज्ञः धर्मवान् अपराजितः इत्युक्तः मुनिना राजा प्रणम्य मुदितः मुनिं भार्यया सह मेधावी जगाम नगरं निजं पैतामहं राज्यं चकारस महामतिः पालयामास धर्मात्मा प्रजाः पुत्रानिव उरसान् एकदा लोमशः नाम महात्मा मुनिः आगतः प्रणिपत्य तम् अभ्यर्च्य प्राञ्जलिः च अब्रवीत् नृपः राजोवाच भगवन् त्वत्प्रसादेन श्रोतुमिच्छामि भो मुने देवी भागवतं नाम पुराणं पुत्रलिप्सया श्रुत्वा वाचं प्रजाभर्तुः प्रीतः प्रोवाच लोमशः धन्यो असि राजन्स्ते भक्तिः जाता त्रैलोक्यमातरी सुरासुर नर आराध्या या परा जगदम्बिका तस्यां चेत् भक्तिः उत्पन्ना कार्यसिद्धिः भविष्यति अतः त्वां श्रावयिष्यामि श्रीमद्भागवतं नृप यस्य श्रवणमात्रेण न किञ्चिदपि दुर्लभम् इत्युक्त्वा सुदिने ब्रह्मन् कथा आरम्भम् अथ अकरोत् पञ्चकृत्वा स शुश्राव विधिवत् भार्यया सह समाप्तिदिवसे राजा पुराणं च मुनिं तथा पूजयामास धर्मात्मा मुदा परमयायुतः हुत्वा नवार्णमन्त्रेण भोजयित्वा कुमारिकाः वाडवांश्च सपत्नीकान् दक्षिणाभिः अतोषयत् अथ कालेन कियता भगवत्याः प्रसादतः गर्भं ददार साराज्ञी लोककल्याणकारकं पुण्ये अथ समये प्राप्ते ग्रहैः सुस्थानसङ्गतैः सर्वमङ्गलसम्पन्ने रेवती सुषुवे सुधं श्रुत्वा पुत्रस्य जननं स्नात्वा राजा मुदान्वितः स सुवर्ण अम्बसा चक्रे जातकर्मादिका क्रियाः यथा विधि च दानानि दत्त्वा विप्रानतोषयत् कृत उपनयनं राजा स अङ्गान् वेदान् अपाठयत् सर्वविद्यानिधिः जातः धर्मिष्ठः अस्त्रविदाम्बरः धर्मस्य वक्ता कर्ता च रैवतो नाम वीर्यवान् नियुक्तवान् अथ ब्रह्मा रैवतं मानवे पदे मन्वान्तराधिपः श्रीमान् गां शशास च धर्मतः इत्थं देव्याः प्रभावो अयं संक्षेपेण उपवर्णितः पुराणस्य च माहात्म्यं को वक्तुं विस्तरात् क्षमः सूत उवाच कुम्भयोनिस्तु माहात्म्यं विधिं भागवतस्य च श्रुत्वा कुमारं च अभ्यर्च्य स्व आश्रमं पुनराययौ इदं मया भागवतस्य विप्राः माहात्म्यम् उक्तं भवतां समक्षं शृणोति भक्त्या पठतीह भोगान् भुक्त्वा अखिलान् मुक्तिम् उपैति च अन्ते इति श्रीस्कन्दपुराणे मानसखण्डे श्रीमद्देवी भागवतमाहात्म्ये चतुर्थोऽध्यायः। श्रीजगदम्बार्पणमस्तु। अथ पंचमोऽध्यायः। ऋषे ऊचुः सूत महाभाग श्रुतं माहात्म्यमुत्तमम् अधुना श्रोतुमिच्छामः पुराणश्रवणे विधिं। सूत उवाच श्रूयतां मुनयः सर्वे पुराणश्रवणे विधिं नराणां शृण्वतां येन सिद्धिः स्यात् सार्वकामिकी। आदौ दैवज्ञम् आहूय मुहूर्तं कल्पयेत् सुधीः आरभ्य शुचिमासं तु मासषट्कं शुभावहं हस्त अश्वी मूल पुष्यरुक्षे ब्रह्म मैत्र इन्दु वैष्णवे सत् तिथौ शुभवारे च पुराणश्रवणं शुभं गुरुभात् वेदाब्ज शारंग अब्धिगुणैः क्रमात् धर्माप्तिः इंदिराप्राप्तिः कथासिद्धिः परं सुखं पीडा अथ भूपतिभयं ज्ञान प्राप्तिः क्रमात् फलं पुराणश्रवणे चक्रं शोधयेत् शिवभाषितम् अथवा प्रीतये देव्याः नवरात्रचतुष्टये शृणुयात् अन्यमासे अपि तिथिवार ऋक्षशोधिते संवारं तादृशं कार्यं विवाह आदौ च यादृशं नवाह यज्ञे चापि अस्मिन् विधेयं यत्ततः बुनैः सहाया बहवः कार्याः दम्भलोभविवर्जिताः चतुराश्च वदान्याश्च देवी भक्तिपरा नराः प्रेष्याः यत्नेन वार्तायियं देशे देशे जने जने आगन्तव्यम् इह अवश्यं कथा देव्याः भविष्यति। सौराश्च गाणपत्याश्च शैवाः शाक्ताश्च वैष्णवाः
सर्वेषामपि सेव्यायियं यतः देवाः स शक्तयः श्रीमद्देवी भागवत पीयूष रसलोलुपैः आगन्तव्यं विशेषेण कथा अर्थं प्रेमतत्परैः ब्राह्मणाद्याश्च ये वर्णाः स्त्रियश्च आश्रमिणः तथा स कामाश्चापि निष्कामाः पातव्यं तैः कथामृतं न अवकाशः कदाचित् स्यात् नवाः श्रवणेऽपि तैः आगन्तव्यं यथा कालं यज्ञे पुण्यात् क्षणस्थितिः विनयेन एव कर्तव्यम् एवम् आकरणं नृणाम् आगतानां च कर्तव्यं वासस्थानं यथा उचितं कथास्थानं प्रकर्तव्यं भूमौ मार्जनपूर्वकम् लेपनं गोमयेन अथ विशालायां मनोरमं कार्यस्थो मण्डपो रम्यः रम्भास्तम्भ उपशोभितः विधानम् उपरिष्टात्तु पताकाध्वजराजितः वक्तुश्चैव आसनं दिव्यं सुख आस्तरण संयुतं रचितव्यं प्रयत्नेन प्राङ्मुखं वापि उदङ्मुखं यथा उचितानि कुर्वीत श्रोतॄणाम् आसनानि च नृणां चैव अथ नारीणां कथाश्रवणहेतवे वाग्मीदान्तश्च शास्त्रज्ञः देवी आराधनतत्परः दयालु निःस्पृहः दक्षः धीरः वक्ता उत्तमः मतः ब्रह्मण्यः देवता भक्तः कथारसपरायणः उदारः अलोलुपः नम्रः श्रोता हिंसादिवर्जितः पाखण्डनिरतः लुब्धः स्त्रैणः धर्मध्वजस्तथा निष्ठुरः क्रोधनः वक्ता देवी यज्ञे न शस्यते संशयच्छेदनाय एकः पण्डितश्च तथा गुणः श्रोतृबोधकृत् अव्यग्रः कार्यः वक्तुः सहायकृत् मुहूर्तदिवसात् अर्वाग् वक्तृश्रोत्रादिभिः जनैः कर्तव्यं क्षौरकर्मादि ततो नियमकल्पनम् अरुणोदयवेलायां स्नायात् शौचं विधाय च सन्ध्यातर्पणकार्यं च नित्यं संक्षेपतः चरेत् कथाश्रवणयोग्यत्वसिद्धये गाश्च दापयेत् समस्तविघ्नहर्तारम् आदौ गणपतिं यजेत् कलशांश्चापि संस्थाप्य पूजयेत् तत्र दिग्भवान् बटुकं क्षेत्रपालं च योगिनी मातृकाः तथा तुलसीं चापि सम्पूज्य ग्रहान् विष्णुं च शङ्करं नवाक्षरेण मनुना पूजयेत् जगदम्बिकां सर्व उपचारैः सम्पूज्य श्रीभागवतपुस्तकं श्रीदेव्याः वाङ्मयी मूर्तिं यथावत् शोभन अक्षरम् कदाचित् विघ्न उपशान्त्यर्थं वृणुयात् पञ्चवाडवान् जाप्यः नवार्णमन्त्रः तैः पाठ्यः सप्तशतीः तव प्रदक्षिणनमस्कारान् कृत्वा अन्ते स्तुतिम् आचरेत् कात्यायिनी महामाये भवानी भुवनेश्वरी संसारसागरे मग्नं माम् उद्धर कृपामये ब्रह्मा विष्णु शिव आराध्ये प्रसीद जगदम्बिके मनो अभिलषितं देवी वरं देहि नमोऽस्तु ते इति सम्प्रार्थ्य शृणुयात् कथां नियतमानसः वक्तारं चापि सम्पूज्य व्यासबुद्ध्या यत आत्मवान् माल्य अलङ्कार वस्त्रादेहि सम्भूष्य प्रार्थयेच्च तं सर्वशास्त्र इतिहासज्ञ व्यासरूप नमोऽस्तु ते कथा चन्द्रोदयेन अन्तस्तमः स्तोमं निराकुरु तद् अग्रे तु नवाः अन्तं कर्तव्या नियमाः तदा विप्रादीन् उपवेश्य आदौ सम्पूज्य उपविशेत् स्वयं श्रोतव्यं स अवधानेन चतुर्वर्गफल आप्तये गृहपुत्रकलत्र आप्त धन चिन्ताम् अपास्य च सूर्योदयं समारभ्य किञ्चित् सूर्ये अवशेषिते मुहूर्तमात्रं विश्रम्य मध्याह्ने वाचयेत् सुधीः
मलमूत्र जयाय येषां लघुभोजनम् इष्यते हविष्यान्तं वरं भोज्यं सकृदेव कथार्थिना अथवा स्यात् फल आहारी पयोभुक् वा घृत अशनः यथा स्यात् न कदा विघ्नः तथा कार्यं विचक्षणैः कथाश्रवणनिष्ठानां वक्ष्यामि नियमं द्विजाः ब्रह्म विष्णु महेशानां मध्ये ये भेददर्शिनः देवी भक्तिविहीना ये पाखण्डाः हिंसकाः कलाः विप्रद्रुहः नास्तिकाः ये न ते योग्याः कथाश्रवे ब्रह्मस्वहरणे दुग्धाः परदारधनेषु च देवस्वहरणे तेषां न अधिकारः कथाश्रवे ब्रह्मचारी सभूषायी सत्यवक्ता जितेन्द्रियः कथा समाप्तौ भुञ्जीत पत्रावल्यां यत आत्मवान् वृन्ताकं च कलिन्दं च तैलं च द्विदलं मधु दग्धम् अन्नं पर्युषितं भावदुष्टं त्यजेत् व्रती आमिषं च मसूर अन्नम् उदक्या दृष्टमेव च रसोनं मूलकं हिङ्गुं फलाण्डुं गृञ्जनं तथा कूष्माण्डं नलिकाशाकं न भुञ्जीत कथावृति कामं क्रोधं मदं लोभं दम्भं मानं च वर्जयेत् विप्रदृक् पतित व्राति अश्वपाक यवन अन्त्यजैः उदक्यया वेदब्राह्मैः न वदेत् यः कथावृति विप्रदृक् पतित व्राति श्वपाक यवन अन्त्यजैः उदक्यया वेदब्राह्मैः न वदेत् यः कथावृति वेद गो गुरु विप्राणां स्त्री राज्ञां मगतां तथा देवानां देवभक्तानां न निन्दां शृणुयादपि विनयं च आर्जवं शौचं दयां च मितभाषणम् उदारं मानसं चैव कुर्यात् यः तु कथावृति शिवत्री कुष्ठी क्षयी रुग्णः भाग्यहीनश्च पापकृत् दरिद्रश्च अनपत्यश्च भक्त्या इमां शृणुयात् कथां वन्द्या वा काकवन्द्या वा दुर्भगा वा मृत अर्भका पतद्गर्भ अङ्गनाया च ताभिः श्राव्या तथा कथा धर्मार्थकाम मोक्षांश्च यो वाञ्छति विनाश्रमं भगवत्याः भागवतं श्रोतव्यं तेन यत्नतः कथादिनानि च एतानि नवयज्ञैः समानिः तेषु दत्तं हुतं जप्तम् अनन्तफलदं भवेत् एवं व्रतं नमाहं तु कृत्वा उद्यापनम् आचरेत् महा अष्टमी व्रतं यद्वत् तथा कार्यं फल ईप्सुभिः निष्कामाः श्रवणेन एव पूताः मुक्तिं व्रजन्ति भोगमोक्षप्रदानॄणां यतः भगवती परा पुस्तकस्य च वक्तुश्च पूजाकार्या तु नित्यशः वक्त्रा दत्तं प्रसादं तु गृह्णीयात् भक्तिपूर्वकं कुमारीः पूजयेत् नित्यं भोजयेत् प्रार्थयेत् च यः सुवासिनीश्च विप्रांश्च तस्य सिद्धिः न संशयः गायत्र्या नाम सहस्रं समाप्तौ अथ वा पठेत् विष्णोः नाम सहस्रं च सर्वदोष उपशान्तये यस्य स्मृत्या च नामोक्त्या तपो यज्ञक्रियादिषु न्यूनं सम्पूर्णतां याति तस्मात् विष्णुं च कीर्तयेत् देव्याः सप्तशती मन्त्रैः समाप्तौ होमम् आचरेत् देवी माहात्म्य मूलेन नवार्णं मनुना अथवा गायत्र्या तु अथवा होमः पायसेन ससर्पिषा यथो भागवतं तु एतत् गायत्रीमयं ईरितं वाचकं तोषयेत् सम्यक् वस्त्रभूषधनादिभिः प्रसन्ने वाचके सर्वाः प्रसन्नाः तस्य देवताः ब्राह्मणान् भोजयेत् भक्त्या दक्षिणाभिश्च तोषयेत् पृथिव्यां देवरूपाः ते तुष्टेषु येषु ईप्सितं फलम् सुवासिनीः कुमारीश्च देवी भक्त्या च भोजयेत् ताभ्यो अपि दक्षिणां दत्वा प्रार्थयेत् सिद्धिम् आत्मनः दद्यात् दानानि च अन्यानि सुवर्णं गाः पयस्विनी
हयान् इवान् मेदिनीं च तस्य स्यात् अक्षयं फलं देवी भागवतं च एतत् लिखितं शोभनाक्षरं हेमसिंहासने स्थाप्य पट्टवस्त्रेण वेष्टितम् अष्टम्यां वा नवम्यां च वाचकाय अर्चिताय च दद्यात् स भोगान् भुक्त्वा इह दुर्लभं मोक्षम् आप्नुयात् दरिद्रः दुर्बलः बालः तरुणः जरटोऽपि वा पुराणवेत्ता वन्द्यः स्यात् पूज्यः मान्यश्च सर्वदा सन्ति लोकस्य बहवः गुरवः गुणजन्मतः सर्वेषामपि तेषां च पुराणज्ञः परो गुरुः पौराणिकः ब्राह्मणस्तु व्यास आसन समाश्रितः आसम् आप्ते प्रसंगे तु नमस्कुर्यात् न कस्यचित् आसम् आप्ते प्रसंगे तु नमस्कुर्यात् न कस्यचित् पौराणिकीं कथां दिव्यां ये अपि शृण्वन्ति भक्तितः तेषां पुण्यफलं नास्ति दुःखदारिद्र्यभागिनां असम्पूज्य पुराणं तु ताम्बूलकुसुमादिभिः ये शृण्वन्ति कथां देव्याः ते दरिद्रा भवन्ति हि कीर्त्यमानां कथां त्यक्त्वा ये व्रजन्ति अन्यथो नराः भोगान्तरे प्रणश्यन्ति तेषां दाराश्च सम्पदः ये तु तुंग आसन आरूढ़ाः कथां शृण्वन्ति दाम्भिकाः ते वायसा भवन्ति अत्र भुक्त्वा निरययातनां ये च आड्य आसन संस्थाश्च ये वीरासन संस्थिताः शृण्वन्ति च कथां दिव्यां ते स्युः अर्जुनशाकिनः कथायां कीर्त्यमानायां ये वदन्ति दुरुत्तरं रासभाः ते भवन्ति इह कृकलासः ततः परं निन्दन्ति ये पुराणज्ञान् कथां वा पापहारिणीं ते तु जन्मशतं दुष्टाः शुनकाः स्युः न संशयः ये शृण्वन्ति कथां वक्तुः समान आसन संस्थिताः गुरुतल्पसमं पापं लभन्ते नरक आलयाः ये च अप्रणम्य शृण्वन्ति ते भवन्ति विषद्रुमाः शयाना येऽपि शृण्वन्ति भवन्ति अजगर अहयः ये कदाचन पौराणीं न शृण्वन्ति कथां नराः ते घोरं नरकं भुक्त्वा भवन्ति वनसूकराः ये कथां न अनुमोदन्ते विघ्नं कुर्वन्ति येषटाः कोटि अब्दं निरयं भुक्त्वा भवन्ति ग्रामसूकराः आसनं भाजनं द्रव्यं फलं वस्त्राणि कम्बलं पुराणज्ञाय यच्छन्ति ते व्रजन्ति हरेः पदं पुराणपुस्तकस्यापि ये पट्टवसनं नवं प्रयच्छन्ति शुभं सूत्रं ते नराः सुखभागिनः पुराणानां तु सर्वेषां श्रवणात् यत्फलं लभेत् तस्मात् शतगुणं पुण्यं देवी भागवतात् लभेत् यथा सरित्सु प्रवरा गंगा देवेषु शङ्करः यथा सरित्सु प्रवरा गंगा देवेषु शङ्करः काव्ये रामायणं यद्वत् ज्योतिषं मत्सु यथा रविः आह्लादकानां चन्द्रश्च धनानां च यथा यशः क्षमावतां यथा भूमिः गाम्भीर्ये सागरो यथा मन्त्राणां चैव सावित्री पापनाशने हरिस्मृतिः अष्टादश पुराणानां देवी भागवतं तथा येन केनापि उपायेन नव कृत्वा शृणोति चेत् न शक्यं तत्फलं वक्तुं जीवन्मुक्तः स एव हि राजशत्रुभये प्राप्ते महामारी भये तथा दुर्भिक्षे राष्ट्रभङ्गे च तत्शान्त्यै शृणुयात् इदम् भूतप्रेतविनाशाय राज्यलाभाय शत्रुतः पुत्रलाभाय शृणुयात् देवी भागवतं द्विजाः श्रीमद्भागवतं यस्तु पठेत् वा शृणुयात् वि श्लोक अर्धं श्लोकपादं वा स याति परमां गतिं भगवत्या स्वयं देव्याः श्लोक अर्धेन प्रकाशितं शिष्यप्रशिष्यद्वारेण तदेव विपुलीकृतम् न गायत्र्याः परो धर्मः न गायत्र्याः परं तपः न गायत्र्याः समो देवः न गायत्र्याः परो मनुः गातारं त्रायते यस्मात् गायत्री येन स उच्यते स अत्र भागवते देवी स रहस्या प्रतिष्ठिता अथो भागवतस्य अस्य देव्याः प्रीतिकरस्य च
अतो भागवतस्य अस्य देव्याः प्रीतिकरस्य च महान्ति अपि पुराणानि कलां न अर्हन्ति षोडशी। श्रीमद्भागवतं पुराणम् अमलं यद् ब्राह्मणानां धनं धर्मः धर्मसुतेन यत्र गतितः नारायणेन अमलः। गायत्र्याश्च रहस्यम् अत्र च मणिद्वीपश्च संवर्णितः। श्रीदेव्याः हिमभूभृते भगवती गीता च गीता स्वयं। गायत्र्याश्च रहस्यम् अत्र च मणिद्वीपश्च संवर्णितः। श्रीदेव्या हिमभूभृते भगवती गीता च गीता स्वयं। तस्मात् न अस्य पुराणस्य लोके अन्यत् सदृशं परम् अथ सदैव संसेव्यं देवी भागवतं द्विजाः। यस्या प्रभावमखिलं न हि वेददाता नो वा हरिः न गिरिशः न हि च अपि अनन्तः। अंशकाः अपि च ते किमुत अन्यदेवाः तस्यै नमोऽस्तु सततं जगदम्बिकायै। यत्पादपङ्कजरजः समवाप्य विश्वं ब्रह्मा सृजति अनुदिनं च बिभर्ति विष्णुः रुद्रश्च संहरति न इतरता समर्थाः तस्यै नमोऽस्तु सततं जगदम्बिकायै। सुधा अकूपारान्तः त्रिदश तरुवाठी विलसिते मणिद्वीपे चिन्तामणिमयगृहे चित्ररुचिरे विराजन्तीम् अम्बां परशिवहृदि स्मेरवदनां नरो ध्यात्वा भोगं भजति खलु मोक्षं च लभते। ब्रह्मा ईश अच्युत शक्राद्यैः महर्षिभिः उपासिता जगदां श्रेयसे सा अस्तु मणिद्वीप अधिदेवता इति श्रीस्कन्दपुराणे मानसखण्डे श्रीमद्देवी भागवतमाहात्म्ये पञ्चमोऽध्यायः समाप्तम्। इदं श्रीमद्देवी भागवतमाहात्म्यम्।